तत्पुरुषाय विद्महे महादेवाय धीमहि कात्यायनाय विद्महे कन्याकुमारी धीमहि तत्पुरुषाय विद्महे वक्रतुंड हरात्मजाय विद्महे हरिपुत्राय धीमहि आंजनेयाय विद्महे वायुपुत्राय धीमहि भास्कराय विद्महे महद्युतिकराय धीमहि ईशानगमनं कारुण्यामृतपूर्णं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहं अस्मत्कुलेश्वरं देवम् अस्मच्छत्रुविनाशनम् अस्मदिष्टप्रदातारं शास्तारं प्रणमाम्यहं पाण्ड्येशवंशतिलकं केरले केलविग्रहम् आत्मत्वानपरं देवं शास्तारं प्रणमाम्यहं पञ्चरत्नाख्यमेतस्यो नित्यं स्तोत्रं पठेन्नरः तस्य प्रसन्नो भगवान् शास्ता वसति मानसे भूतयापद रक्ष रक्ष महाबाहो शास्त्रे तुभ्यं नमो नमः भूतनाथ सदानन्द सर्वभूतदयापर रक्ष रक्ष महाबाहो शास्त्रे तुभ्यं नमो नमः भूतनाथ सदानन्द सर्वभूतदयापर रक्ष रक्ष महाबाहो शास्त्रे तुभ्यं नमो नमः शबरी पर्वते पूज्यं शान्तमानस संस्थितं भक्त्यो घनामहङ्कारम् अय्यप्पं प्रणमाम्यहं स्वामी शरणमय्यप्प स्वामी शरणमय्यप्प स्वामी शरणमय्यप्प प्रार्थना पूर्वक नमस्कारान् समर्पयामि यानि कार्यपापानि जन्मान्तरतानि च तानि तानि प्रक्षन्ते प्रक्षणपदे पापोऽहं पापकर्माणां पापात्मा पापसम्भव त्राहि मां कृपया देव शरणागतवत्सल अन्यदा शरणं नास्ति त्वमेव शरणं मम तस्मात् नमः पार्वतीपदे हर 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 महादेव हर తెలిసి తెలియక చేసిన తప్పులను మన్నించే హరిహర సుతన్ ఆనందలిప్తన్ అయ్యనయ్యప్ప స్వామియే శరణమయ్యప్ప స్వామి శరణం. ఈరోజు 18వ హరిదాస్ గారు వారిని ఆశీర్వదించవలసిందిగా కోరుతున్నాం. స్వామియే శరణమయ్యప్ప.